अद्य काव्य प्रकाशे अलंकारद्वयं विचारणीयं वर्तते। प्रथमः अलंकारः अस्ति भाविकम्, द्वितीयः अलंकारः वर्तते काव्यलिंगम्। तत्र भाविकालंकारस्य लक्षणम् एवं अस्ति। प्रत्यक्षाइव यद्भावाः क्रियन्ते भूतभाविनः तद्भाविकम्। भावाः, अत्र भाव शब्दस्य अर्थः पदार्थः। तो भावाः पदार्थाः, कीदृशाः पदार्थाः? तो भूतभाविनः। ये पदार्थाः भूताः सन्ति, अतीताः सन्ति, एवं ये पदार्थाः भाविनः आगामिनः सन्ति। बाह्ये जगति ये पदार्थाः अतीताः पूर्वकालिकाः, ये च पदार्थाः आगामिनः ते भूतभाविनः पदार्थाः यत् प्रत्यक्षा इव क्रियन्ते, प्रत्यक्ष विषया इव क्रियन्ते तद भाविकम् अस्ति। अत्र क्रियन्ते कर्मणि लकारः, भावाः सन्ति, पदार्थाः कर्माणि सन्ति। कर्ता यत्र कविः वर्तते। कविः कदाचित् यदा काव्यं लिखति तदा अतीतान् अपि पदार्थान् तथा वर्णयति येन ते पदार्थाः सहृदयेन साक्षात् क्रियमाणाः इव प्रतिभासन्ते। एवं कविना कदाचित् ते पदार्थाः ये भाविनः सन्ति तेषामपि तथा वर्णनं क्रियते येन ते पदार्थाः सहृदयेन प्रत्यक्ष विषयतया अनुभूयन्ते। तर्हि अर्थः वर्तते कविकर्तृकं भूतभावि पदार्थ कर्मकं यत् प्रत्यक्षीकरणं तत् भाविकम् उच्यते। अथवा कविकर्तृकं
प्रत्यक्ष सदृश भूत भावी पदार्थ कर्मकम यत करणम कृति वर्णनम वा यत वर्तते तद भाविकम अस्ति। अत्र कविना भूत भाविनः अपि पदार्थाः प्रतिभा रूपेण शिवस्य तृतीय चक्षुषा साक्षात्कृत्य वर्ण्यन्ते। अत्र प्रत्यक्ष शब्दः लौकिक प्रत्यक्ष परः वर्तते। भूत भावी पदार्थानां लौकिक प्रत्यक्षायमानत्वं लौकिक प्रत्यक्ष विषयता या वर्तते सा यत्र प्रतिपाद्यते तो तत्प्रतिपादनं भाविकम् अस्ति। भूताः पूर्वकालिकाः भाविनः उत्तरकालिकाः भावाः पदार्थाः कविना यत् प्रत्यक्षा इव क्रियन्ते प्रत्यक्ष विषयतया अभिधीयन्ते। प्रत्यक्ष विषयतया अभिधानम यदस्ति तत् प्रत्यक्षतया अर्थात ते पदार्थाः कविना अलौकिक प्रत्यक्ष विषयाः भवन्ति। सहृदयेनापि अलौकिक प्रत्यक्ष विषयतया ते अनुभूयन्ते, किन्तु सहृदयेन तादृशेषु पदार्थेषु लौकिक प्रत्यक्ष विषयतायाः अनुभवः क्रियते। तो अलौकिक प्रत्यक्ष विषयाः अपि भूतभाविनः पदार्थाः लौकिक प्रत्यक्ष विषयतया यत् कविना अभिधीयन्ते तत् अभिधानम् भाविकम् अस्ति। यथा योगिनः भावनावशात् संस्कार विशेषस्य बलात् अतीतम् अनागतं च वस्तु प्रत्यक्षीकुर्वन्ति तथैव अत्र भावनावशात् वासना विशेषवशात् काव्यार्थ तत्वविदः ये सन्ति ते भूतानपि भाविनः अपि पदार्थान् साक्षात् कुर्वन्ति। अप्रत्यक्षाः अपि पदार्थाः कविना प्रत्यक्षा इव यत्र वर्ण्यन्ते तत्र भाविक नामकः अलङ्कारः। भाविक इति नामकरणम् अस्ति। अस्मिन् अलङ्कारे कवेः भावः भवति, अभिप्रायः एव आस्वाद्यमानः भवति।
मुख्यतया सहृदयाः कवेः अभिप्रायं भावं भावयन्ति सहृदयाः कवेः भावम् अभिप्रायं भावयन्ति अत्र। अतः भाविकम् इति यस्य नाम वर्तते। कवेः भूतभाविनां पदार्थानां अभिधाने कवेः भूतभावी पदार्थानां लौकिक प्रत्यक्षतया अभिधाने यह वर्तते अभिप्रायः स एवात्र भाव शब्देन अभिहितः। स भावः अत्र कवेः अभिप्रायः मुख्यतया चर्व्यमाणः भवति। अतः भाविकम् इत्यस्य अलङ्कारस्य अभिधानं वर्तते। वृत्तौ लिखितं भूताश्च भाविनश्च इति द्वन्द्वः वर्तते। भावः कवेः अभिप्रायः अत्र भवति अस्मिन् अलङ्कारे इति भाविकम् उच्यते। अत्र एवं वृत्तौ भाविक पदस्य व्युत्पत्तिः दर्शिता अस्ति। कवेः अभिप्रायः अत्र भूतभाविनोः अपि लौकिक प्रत्यक्ष विषयतया प्रतिपादनस्य अभिधानस्य इच्छा वर्तते। उदाहरणम् अस्ति आसीदञ्जनमत्रेति पश्यामि तव लोचने भाविभूषण संभारां साक्षात् कुर्वे कथयति। नायिकायाः यः साक्षात्कारः वर्तते। नायकः यदा नायिकां पश्यति तदानीं तस्य नेत्रे अंजनं नास्ति, कज्जलः नास्ति। स कज्जलः अंजनं स्नानादिवशेन नायिकायाः नेत्रात् अतीतं प्रोञ्छितं ध्वस्तं। तदानीं स नायकः नायिकां कथयति अत्र तव लोचने अंजनम् आसीत् इति अहं पश्यामि। पश्यामि चक्षुषा प्रत्यक्षीकरोमि। यद्यपि तत्र अंजनं नास्ति, अंजनम् अतीतं वर्तते, तथापि यत्र कविना वर्ण्यते यत् नायकः कथयति अतीतमपि अंजनम् अहं चक्षुषा साक्षात् करोमि। कविः विवक्षति
कवेः अभिप्रायः वर्तते तत्र यत् स नायकः अतीतेऽपि अंजने चाक्षुष प्रत्यक्षं करोति। नायकस्य अतीतेऽपि अंजने चाक्षुष विषयता अस्ति। अतीतम् अपि अंजनं नायकस्य नेत्र विषयः भवति। एवं अत्र नायिकायाः लोचने अतीतम् अपि अंजनम् अतीतः अपि अंजन रूपः पदार्थः चाक्षुष प्रत्यक्ष विषयतया वर्णितः। वस्तुतः अत्र चाक्षुष प्रत्यक्ष विषयता नास्ति। अतीतेन पदार्थेन चक्षुषः सन्निकर्षाभावात् वास्तवं चाक्षुष प्रत्यक्ष विषयत्वं नास्ति अत्र अंजने। अतएव लक्षणे इव पदम् उपात्तम्। अतीते अंजने लौकिक प्रत्यक्ष विषयत्वमिव लौकिक चाक्षुष प्रत्यक्ष विषयत्वमिव अत्र अस्ति। आसीतित्यनेन अंजनस्य अतीतता प्रतिपादिता अस्ति। पुनः अस्य पद्यस्य उत्तरार्धे उच्यते भाविभूषण संभारां साक्षात् कुर्वे तवाकृतिम्। तव नायिकायाः आकृतिम् आकारम् अहं साक्षात् करोमि। कीदृशीं तवाकृतिम्? भावी वर्तते भूषणानाम् अलंकाराणां संभारः समूहः यत्र तथा भूतां तव आकृतिम् अहं साक्षात् करोमि। यद्यपि अत्र नायिका मन्ये स्नानात् उत्तीर्णा वर्तते, अतः तस्याः लोचने अंजनं तु नास्ति, किन्तु अतीतमपि अंजनं लौकिक प्रत्यक्ष विषयतयैव कविना अत्र पश्यामि इति पदेन प्रतिपादितम्। उत्तरत्र इदानीं नायिका अलंकृता नास्ति। स्वकीयाम् आकृतिं स्वकीयं मुखं सा अलंकरिष्यति, किन्तु अयं नायकः योगिवत् भाविनम् अपि भूषण संभारं भूषण समूहम् अक्षिलक्षीकरोति, चक्षुषा साक्षात् करोति। साक्षात् इति पदेन प्रत्यक्ष विषयता उक्ता। यद्यपि योगिनां कृते
भावी पदार्थे अतीत पदार्थे च अलौकिक प्रत्यक्ष विषयता वास्तवी भवति। प्रत्यक्ष विषयता तत्र वास्तवी वर्तते, किंतु अत्र लौकिक प्रत्यक्ष विषयता अंजने भावी भूषण संभारे च वास्तवी नास्ति। अतएव प्रत्यक्ष विषयम इव भावी भूषण संभाराम तवाकृतिम करोमि एवं अतीतम अपि अंजनम लौकिक प्रत्यक्ष विषयम इव करोमि। अत्र नायकस्यापि मानस प्रत्यक्षम वर्तते कि एवं तत्र अंजनम भविष्यति एवं च भूषणानां विन्यासः अत्र भविष्यति इति मनसा स विचारयति। अत्र अतीते अंजने भावी भूषण संभारे च मानस प्रत्यक्ष विषयता नायकस्य अस्ति, किंतु लौकिक प्रत्यक्ष विषयतया अत्र अतीतस्य अंजनस्य भाविनः भूषण संभारस्य च वर्णनम वर्तते। एवं अत्र कविना भाविनः भूषण संभारस्य अतीतस्य अंजनस्य च लौकिक प्रत्यक्ष विषयतयेव प्रतिपादनम अस्ति। वृत्तौ उक्तम् आद्ये भूतस्य द्वितीये भाविनो दर्शनम। दर्शनम चाक्षुष प्रत्यक्ष विषयीकरणम, चक्षुषा ज्ञानम अत्र वर्तते। आद्ये उत्पूर्वार्धे भूतस्य अंजनस्य, द्वितीयार्धे भाविनः भूषण संभारस्य च, आकृतौ भाविनः आभूषण समूहस्य च दर्शनम अस्ति। एवं अत्र वक्तुं शक्यते यत् अतीतस्य भाविनश्च पदार्थस्य लौकिक प्रत्यक्ष विषयतया कविगता या प्रतिपिपादयिषा वर्तते, कविगता या प्रतिपादनस्य इच्छा वर्तते, स्वेच्छा भाविकालंकारः अस्ति। एतादृशः कवेः अभिप्रायः अतीतस्य भाविनश्च पदार्थस्य लौकिक प्रत्यक्ष विषयतया इव प्रतिपादनस्य या इच्छा वर्तते, सा इच्छा तो
कवौ समवाय संबंधेन तिष्ठति, किंतु अर्थे विषयता संबंधेन वर्तते। अतः भाविक नामालंकारः अर्थगतः। दशमे उल्लासे ही अर्थगतानां अलंकाराणां विवेचनस्य प्रसंगः वर्तते। तर्हि एवं समासेन वक्तुं शक्यते अतीतस्य भाविनश्च पदार्थस्य लौकिक प्रत्यक्ष विषयत्वेन प्रतिपादनम भाविकम इति सामान्येन वक्तुं शक्यते। अस्मिन् प्रतिपादने भावः कवेः भवति। अग्रिमः अलंकारः वर्तते काव्यलिंगम। यद्यपि लिंग शब्दः न्यायादि दर्शने ज्ञापक हेतुबोधकः वर्तते। यथा पर्वतो वह्निमान् धूमात्, अत्र धूमः लिंगम उच्यते। धूमो हि पर्वते लीनम अप्रत्यक्षम वह्निं गमयति। तो लीनम अर्थम यत गमयति बोधयति तत् लिंगम उच्यते। तो धूम दर्शनेन तत्र वह्नेः अनुमिति भवति। धूम रूपम लिंगम वह्निम अनुमिति विषयं करोति। तर्हि धूमः ज्ञापकः वर्तते। तो लिंग शब्दः यद्यपि ज्ञापक परत्वेन प्रसिद्धः अस्ति, किंतु अत्र लिंग शब्दः ज्ञापक हेतुपरः नास्ति, कारक हेतुपरः वर्तते। तो काव्यस्य लिंगम अर्थात काव्यस्य कारकम कारणम। अत्र काव्य हेतुः इति वक्तुं शक्यते। अतएव हेत्वलंकारत्वेन काव्यलिंगमेव मम्मटेन अग्रे प्रतिपादितम्। कारकम हेतुः सपदार्थः भवति यः पूर्वम् अविद्यमानं केनचित् इंद्रियेण अप्रत्यक्षीकृतं पदार्थं जनयति। यथा कुंभकारः तस्य दंडः चक्रम मृत्तिका च घटस्य कारकं कारणं भवति। मृत्तिकादीनां व्यापारात् पूर्वं तन्मृत्तिकायां घटरूपः पदार्थः न केनचित् साक्षात्कृतः। सत्कार्यवादे तत्र घटोपि
तिष्ठतु नाम, किंतु कारणे सूक्ष्म रूपेण विद्यमानस्य कार्यस्य इंद्रिय गोचरतापत्ति इंद्रियेण विषयीकरणम एव उत्पत्ति जन्म वा उच्यते जनि प्रादुर्भावे अस्त्येव। तर्हि घट मृत्तिका दंडादयः सन्ति कारक कारणानि। यदा स घटः मृत्तिका चक्रादि व्यापारेण कुंभकारस्य अन्यस्य वा इंद्रिय विषयः भवति, अग्नौ पच्यते, तदापि स बहुभिः इंद्रिय विषयः क्रियते, स दृश्यते। असौ एव घटः यदि केनचित् स्वगृहम् आनीतः, स घटः कदाचित् वस्त्रेण आच्छादितः, तदा वस्त्रापसारणे सति स घटः पुनः इंद्रिय गोचरः भवति। अतः तत्र वस्त्रापसारणं यत् वर्तते तत् घटस्य इंद्रिय गोचरतायाः कारणं यदस्ति तत् ज्ञापकं वर्तते। घटः अंधकारे तिरोहितः भवति, यदा प्रदीपः आनीयते तदा प्रदीपेन पुनः घटः इंद्रिय गोचरः भवति। पूर्वम् इंद्रिय गोचरी भूतस्य पदार्थस्य पुनश्च अंधकारादिना इंद्रिया गोचरतां प्राप्तस्य पदार्थस्य पुनः इंद्रिय गोचरतायाः कारणं यत् भवति प्रदीपादि तत्कारकं तद्ज्ञापकं कारणम् उच्यते। अत्र काव्यलिंगालंकार प्रकरणे लिंग शब्दस्य अर्थः वर्तते कारकं कारणम्। यथा कारकं कारणं विना कार्यं नोत्पद्यते, नेन्द्रिय विषयतां प्राप्नोति, तथैव अत्र कारकत्वं वर्तते। तत्रापि काव्यपदं प्रयुक्तं वर्तते। काव्यस्य जः हेतुः भवति, काव्ये जः हेतुत्वेन वर्ण्यते, तत् काव्यलिंगं वर्तते। तो काव्यं कवि प्रतिभायाः गोचरं भवति। अतः कवि प्रतिभा विषयः चमत्कारी यः कारकः हेतुः स काव्यलिंगम् इति काव्यलिंग शब्दस्य अर्थः संपद्यते। तेन दंडेन घटः इत्युक्तौ काव्यलिंगम् अलंकारः न भवति। यद्यपि दंडेन घटः इति कथनेन दंड पदार्थस्य कारक हेतुता घटं प्रति प्रतीयते। तत्र उच्यते हेतोः कारक कारणस्य वाक्यार्थ पदार्थता काव्यलिंगम अस्ति
कारक रूप हेतोः कारक कारणस्य यदा वाक्यार्थता भवति अथवा पदार्थता भवति, कश्चन वाक्यार्थः कश्चन पदार्थः पदार्थान्तरस्य वाक्यार्थान्तरस्य वा हेतुत्वेन यत्र वर्ण्यते कारक कारणत्वेन वर्ण्यते तत्र काव्यलिंगम अलंकारः भवति। तो हेतोः वाक्य पदार्थता, अत्र वाक्यं च पदं च वाक्य पदे इति द्वंद्व समासः। अस्मिन् द्वंद्व समासे अल्पस्वरवत्वेन यद्यपि पदशब्दस्य पूर्वः प्रयोगः व्याकरण दृष्ट्या उचितः, तथापि पदापेक्षया व्याकरण शास्त्रे वाक्यस्य अभ्यर्हितत्वं स्वीक्रियते। अतः वाक्यपदीयं यथा भवति तथैव अत्रापि वाक्यपदं पूर्वम् उक्तम्। पुनः अग्रे वर्तते वाक्यपदयोः अर्थौ वाक्यपदार्थः तस्य भावः वाक्यपदार्थता। तर्हि अर्थता इति पदस्य प्रत्येकं योगः तो वाक्यार्थता पदार्थता च काव्यलिंगम अस्ति। कारक कारणगतं यत् वर्तते वाक्यार्थत्वं पदार्थत्वं च तत् काव्यलिंगम्। अत्र एकः अपि वाक्यार्थः कारक हेतुत्वेन वर्ण्यते, द्वौ त्रयः अपि वा वाक्यार्थाः कारक हेतुत्वेन वर्ण्यन्ते। अत्र वचनं विवक्षितं नास्ति। पदार्थता यत्र अत्र एकस्य पदार्थस्य यत्र हेतुता वर्ण्यते अथवा अनेकेषां पदार्थानां हेतुता वर्ण्यते तत्रापि काव्यलिंगं भवति। एवं पदार्थ हेतुकम एक पदार्थ हेतुकम काव्यलिंगम, अनेक पदार्थ हेतुकम एवं च वाक्यार्थ हेतुकम इति काव्यलिंगम त्रिधा भवति। हेतु रूपेण वर्ण्यमानः पदार्थः क्वचित् एक पदार्थ रूपः भवति, क्वचित् द्वित्र पदार्थ रूपः भवति, क्वचिच्च वाक्यार्थ रूपः भवति इति त्रिधायं वर्तते काव्यलिंगालंकारः। तत्र वाक्यार्थ हेतु रूपेण यत्र वर्ण्यते तत्र उदाहरणं दीयते। तो हेतोः वाक्यार्थता यथा कश्चित् भक्तः भगवन्तं शिवं कथयति वपुः प्रादुर्भावादनुमितमिदं जन्मनि पुरा
पुरारे न प्रायः क्वचिदपि भवन्तं प्रणतवान् नमन्मुक्तः सम्प्रत्यहमतनुरग्रेऽप्यनति भाक् महेश क्षन्तव्यं तदिदमपराधद्वयमपि। हे महेश, मया अपराधद्वयं कृतं, तत् अपराधद्वयं भवता क्षन्तव्यं। किं वर्तते अपराधद्वयं तर्हि कथयति। जन्मान्तरे अहं भवन्तं कदाचिदपि न प्रणतवान् तव प्रणामन् अहं न कृतवान् त्वां न प्रणतवान् जन्मान्तरे। तर्हि महेशः प्रष्टुं शक्नोति, कथं जानासि त्वं कि जन्मान्तरे त्वं न मां प्रणतवान्। तर्हि अनुमानं कथयति वपुः प्रादुर्भावात्। इदं यत् मम वपुः वर्तते, मनुष्य रूपं शरीरं यत् वर्तते, तस्य प्रादुर्भावः जातः। अहम् आत्मा अस्मि, मया शरीर धारणं कृतं, मनुष्य शरीरं धृतं। तो यदि जन्मान्तरे भवन्तं प्रति मया प्रणामः कृतः अभविष्यत्, तदा तु मुक्तिः मम अभविष्यत्, शरीर धारणं कुतः स्यात्। तो इदं रुधिरमेदो मज्जापूयमयं घृणास्पदं शरीरं मया धृतं। शरीरस्य प्रादुर्भावः जातः अनेन अनुमीयते यत् जन्मान्तरे तव प्रणतिः न कृता, भवान् न प्रणतः। तो वपुः प्रादुर्भावात् वपुषः शरीरस्य प्राकट्यात् इदम् अनुमित्यं यत् हे पुरारे, हे त्रिपुरुषत्रो, प्रायः पुराजन्मनि भवन्तम् अहं न प्रणतवान्, क्वचिदपि कस्मिंश्चिदपि स्थाने त्वां न प्रणतवान्, अन्यथा मम तु मुक्तिः पूर्वमेव अभविष्यत्। पुनः अद्य भवन्तम् अहं प्रणमामि। तो प्रणाम कारणात् अहम् इदानीं मुक्तः भवामि। तो मुक्तः यदा भविष्यामि शरीरं न भविष्यति, तदा पुनः तव प्रणामः न भविष्यति। तो जन्मान्तरेऽपि गतजन्मनि अपि तव प्रणतिः मया न कृता। एवं च इदानीं यदा अहं मुक्तः भवामि, तर्हि आगामिनि अपि जन्मनि तव प्रणामः न मया करिष्यते। एवं प्रणामद्वयाकरणम् अपराधद्वयं वर्तते। नमन्मुक्तः सम्प्रति अस्मिन् काले मुक्तः नमन् त्वां प्रणमन्, मुक्तः सन्यहं पुनः अतनुः शरीररहितः न तनुः यस्य स अतनुः सन् अग्रे आगामिनि अपि जन्मनि अनतिभाक् भविष्यामि। न नतिः अनतिः, तो अनतिं भजते इति अनतिभाक्, अप्रमाणभाक्, अप्रमाणकारी, अप्रणामकारी अहं भविष्यामि। तो हे महेश, इदम् अपराधद्वयं मम क्षन्तव्यम्। अत्र अनमनं
महेशस्य अनमनं वर्तते अपराधः। वस्तुतः यत्र अनमनस्य अपराधयोश्च हेतुमद्भावः कार्यकारणभावः न संभवति, किंतु अत्र अनमनेन दुरित विशेषः जातः, दुरदृष्ट विशेषः यः जातः वर्तते स एव कार्यत्वेन विवक्षितः अस्ति। तव प्रणामाकरणेन यह दुरित विशेषः वर्तते मामकीनः, पाप विशेषः यः मामकीनः वर्तते, स पाप विशेषः एव अस्ति अपराधः। अनमनजन्यः पाप विशेषः अपराधः, सोपराधः क्षन्तव्यः अर्थात अपाकरणीयः। स पाप विशेषः भवता नाशनीयः इति अभिप्रायः अत्र वर्तते। तो अत्र अपराधद्वये पूर्वापर जन्मनोः अनमनं यत् वर्तते तत् हेतुरूपेण प्रतिपादितम्। महेश नमना भावः अपराधद्वयस्य जनकः वर्तते, पाप विशेषः एव वर्तते अपराधः। एवं अपराधद्वये अर्थात पाप विशेष द्वय रूपे अपराधे पूर्वापर जन्मनोः अनमनं नमना भावः अत्र हेतुत्वेन प्रतिपादितः। तत्र पूर्वं पुरा जन्मनि अहं भवन्तं न प्रणतवान् इति वाक्यार्थः वर्तते। प्रणतेः अभावः वाक्यार्थः अस्ति। अत्र ये वाक्यार्थः पुनः द्वितीयः वाक्यार्थः वर्तते। नमन्मुक्तः सम्प्रत्यहमतनुरग्रे अनतिभाक्। शरीराभावेन पुनः प्रणामाभावः द्वितीयः वाक्यार्थः। यतो हि वाक्यं भवति सम्प्रति भवन्तं नमन् अतनुः सन् अहम् अग्रे अपि अनतिभाक् भविष्यामि इति वाक्यार्थः। एवं वाक्यार्थद्वयम् अत्र वर्तते। यत्र महेश नमना भावः प्रतिपादितः अस्ति, तर्हि अत्र वाक्यार्थद्वयम् अपराधद्वयं प्रति पाप विशेष रूपापराधद्वयं प्रति कारक हेतुत्वेन प्रतिपादितं वर्तते। यदि नमनम् अभविष्यत् तदा कुतः पाप विशेष रूपः अपराधः स्यात्। एवं हेतोः अत्र नमना भाव रूपस्य हेतोः अत्र वाक्यार्थता वर्तते। वाक्यार्थ रूपः वर्तते नमना भावः। एवं वाक्यार्थस्य यत्र हेतुतया प्रतिपादनम्
तत्र काव्यलिंगम। अत्रापि हेतोः वाचकं पदम न वर्तते। कार्य कारण भावः यत्र अनमनस्य अपराधेन सहजः कार्य कारण भावः वर्तते, स सोऽर्थतः विशेषण विधया भाषते। यदि साक्षात् पंचम्यादिना कार्य कारण भावः उक्तः भवति, तत्र केचन आलंकारिकाः चमत्कृतेः अभावं पश्यन्ति, अतः तत्र न मन्यते काव्यलिंगस्य अलंकारता। यदि एवं उक्तं भवेत् कि पुरापि नमनाभावात् आगामी जन्मनि अपि नमनाभावात् जन्यम यत् वर्तते अपराधद्वयं तच्छन्तव्यं, तदा पंचम्या हेतु हेतु मद्भावस्य उक्तत्वात् काव्यलिंगस्य अलंकारता न। एवं हेतोः अत्र वाक्यार्थता वर्तते। अनेक पदार्थता। यत्र अनेके पदार्थाः, ये पदार्थाः वाक्य भावं न प्राप्ताः साकांक्षाः एव भवन्ति, ते अनेके पदार्थाः यत्र कारणत्वेन वर्ण्यन्ते, तस्य उदाहरणम् अस्ति। प्रणयी सखी सलील परिहास रसाधिगतैः ललित शिरीष पुष्पम हननैरपि ताम्यति यत् वपुषि बधाय तत्र तव शस्त्रमुपक्षिपतः पततु शिरस्य काण्डयम दण्ड इवैष भुजः। अत्र भवभूति विरचितस्य मालती माधव प्रकरणस्य पंचमे अंके इदं पद्यं वर्तते। तत्र या नायिका वर्तते मालती, तां मालतीम् अघोरघण्ट नामकः यः वर्तते कश्चन कापालिकः, स मालतीं श्मशाने बलिं कर्तुम् उद्यतः। असहाया मालती विलपति, तदानीमेव माधवः तत्र आगच्छति। अघोर घंटं प्रति कथयति, अरे मूर्ख, एषा या मालती वर्तते तस्याः वपुः शरीरम् अतीव कोमलम् अस्ति, यत् शरीरं ललित शिरीष पुष्प हननैः अपि ताम्यति, ग्लानिम् अनुभवति। शिरीष पुष्पम अतीव कोमलम वर्तते, तो ललित शिरीष पुष्प हननैः अपि खेदम् अनुभवति मालत्याः यत् शरीरम्। यदा सख्यः एतां मालतीं परिहासवशादपि शिरीषपुष्पेन घ्नन्ति, सख्यः शिरीषपुष्पैः अस्याः शरीरे प्रहारं कुर्वन्ति, तदापि कोमल शिरीष पुष्पेनापि महान्तं खेदम् अनुभवति अस्याः शरीरम्। प्रणयिन्यः याः सन्ति सख्यः, तैः ताभिः सखीभिः अथवा तासां सखीनां प्रणयिनीनां सखीनां सलीलः यः वर्तते परिहासः, तपरिहासरसेन अधिगतैः ललित शिरीष पुष्प हननैः अपि ताम्यति।
तत्र एव वपुषि त्वं शस्त्रम् उपक्षिपसि तदेव शरीरम् अतीव कोमलं कोमलतमं शरीरं त्वं खड्गेन हन्तुम इच्छसि शस्त्रं तत्र क्षिपसि अतः तत्र वपुषि शरीरे शस्त्रम् उपक्षिपतः खड्गं प्रहरतः तव शिरसि तव मस्तके अयं मम भुजः पततु। मम भुजः अस्ति कथम् अकाण्ड यमदण्डः इव यः केनचिदपि न म्रियते स यमस्य दण्डेन अवश्यं म्रियते। अतः अकाण्डः यः पतितः वर्तते अनवसरः यमदण्डः तत्र तत्सदृशः मम भुजः तव शिरसि पततु। अत्र माधवः स्वकीयं यमदण्डकठोरं भुजम् अघोरघण्टस्य शिरसि पातयति। तर्हि अघोरघण्टशिरोरूपेऽधिकरणे माधव संबंधी भुजकर्तृकं यत् पतनं वर्तते तत् वाक्यार्थः वर्तते। तो भुजपातः यत्र वाक्यार्थः, तो भुजपातं प्रति हेतुः कः वर्तते? तर्हि हेतुः अस्ति तत्र शरीरे शस्त्रोपक्षेपः। कोमलतमे मालविका शरीरे शस्त्रस्य प्रहारः। तो शस्त्रोपक्षेपः यत्र यः वर्तते स एकस्य पदस्य अर्थः नास्ति। तत्र शस्त्रम् उपक्षिपतः, तो शस्त्रम् इति एकं पदम्, पुनः उपक्षिपतः इति द्वितीयं पदम्। उपक्षेपण क्रियायाः अधिकरणं तत्र वर्तते वपुषि। वपुषि इत्यस्य विशेषणं तत्र। तर्हि कोमलतम शरीर रूपाधिकरणे शस्त्रोपक्षेपः अयम् अनेक पदानाम् अर्थः वर्तते। तो अनेक पदानाम् अर्थः यत्र भुजपातं प्रति हेतुः भवति। हेतुत्वेन यत्र प्रतिपादितः अस्ति। वपुषि बधाय तत्र तव शस्त्रमुपक्षिपतः इति यत् वर्तते पद समुदायः तादृश शस्त्रोपक्षेप प्रतिपादकः शस्त्र प्रयोग प्रतिपादकः यः वर्तते एतादृशः पदार्थ समुदायः पद समुदाय बोध्यः पदार्थ समुदायः स वाक्यार्थः नास्ति। यतो हि यत्र क्रिया नास्ति तस्मात् साकांक्षः अयं वर्तते। तिङन्त क्रिया भावेन साकांक्षता यत्र भवति अतः वपुषि बधाय तत्र शस्त्रमुपक्षिपतः शिरीषादपि कोमले शरीरे वध प्रयोजनकं वधजनकं शस्त्रकर्मकं यत् उपक्षेपणं वर्तते तत् पदसमूहस्य अर्थः असौ पदसमूहः तिङन्तत्वाभावेन न वाक्यार्थताम् आपन्नः वाक्यार्थः हि निराकांक्षः भवति।
वपुषि वधाय तत्र तव सत्रमुपक्षिपतः इति कथने तु अत्र साकांक्षता भवति। अतः अनेक पदार्थता अत्र हेतोः वर्तते। एवं क्वचित् हेतोः एक पदार्थता भवति। तत्र कश्चन शिवभक्तः भगवन्तं शिवं कथयति भस्मोद्धूलन भद्रमस्तु भवते। भस्म वर्तते उद्धूलनम आलेपनम यस्य स हे भस्म विलेपन शिव भवते भद्रम वस्तु तुभ्यं कल्याणं भवतु। चतुर्थी चायुश्च मद्र भद्र कुशल सुखार्थ हितैः इति चतुर्थी यत्र जाता। हे शिव भस्म विलेपन शिव तव कल्याणं भवतु। पुनः स भक्तः रुद्राक्षमालां जपति। अतः रुद्राक्षमालां प्रति अपि कथयति हे रुद्राक्षमाले तव शुभं भूयात् भवते शुभं भूयात्। पुनः यह शिवालयः वर्तते तत्र सोपान परंपरा वर्तते। निःश्रेणी समूहः अस्ति। स भक्तः प्रतिदिनं तां सोपान परंपरां मार्जनादिना सेवते। तत्र शिरः प्रतिदिनं नमयति दंडवत् प्रणामं करोति। तत्तामपि कथयति हा सोपान परंपरां। तो हा इति योगेन सोपान परंपरा इत्यत्र द्वितीया जाता अभितः परितः समया निकषाः प्रतियोगेपि। तो हे सोपान परंपरा त्वं शोच्यायसि शोचनीयां दशां प्राप्तासि। त्वं तु गिरिसुता कान्तालयालंकृतिं त्वं गिरिसुता या वर्तते पार्वती तस्याः यः कान्तः शिवः तस्य यः आलयः वर्तते यत् मंदिरं वर्तते गृहं देवालयः तस्य त्वम् अलंकृती भूतासि। त्वमपि शोचनीयतां दशां प्राप्तासि। कथं कि अद्यहं मोक्षं प्राप्नोमि भगवतः शिवस्य प्रसादात्। अतः रुद्राक्षमाले त्वामपि त्यजामि। हे शिव भवन्तम् अपि अहं त्यजामि यतो हि अहमेव त्वं भवामि। एवं सोपान परंपराः या सन्ति ताः अपि शोचनीयतां प्राप्ताः। तासां सोपान परंपराणां मार्जनादिभिः सेवनम् अहं न करिष्यामि। अद्याराधन तोषितेन विभुना। अद्य आराधनेन तोषितः यः वर्तते विभुः शिवः तेन मोक्षः दत्तः। स मोक्षः वर्तते महामोहः। यतो हि तत्र भेदस्य किमपि ज्ञानम् एव न भवति। तो युष्मत् मोक्ष नामनि महामोहे निधीयामहे। अद्य यः शिवः वर्तते स शिवः सन्तुष्टः जातः। असौ सन्तुष्टः शिवः मां मोक्ष नामके महामोहे निदधाति स्थापयति। अद्य आराधन तोषितेन विभुना शिवेन अहं मोक्षः वर्तते नाम यस्य तस्मिन् मोक्ष नामके महामोहे तेन शिवेन निधीयामहे स्थाप्यामहे। उसमें मैं स्थापित किया जा रहा हूं। मोक्ष नामक महामोह में डुबाया जा रहा हूं। अत्र मोक्ष नामनि महामोहे इति उक्तम्। मोक्षे अत्र महामोहत्वं प्रतिपादितं। मोक्षः यः भवति स महामोह सदृशः।
तर्हि महामोहत्वं यत् वर्तते मोक्षे तस्य कारणं किं वर्तते? तो कारणं तत्र प्रतिपाद्यते यत् शिवस्य रुद्राक्षमालायाः सोपान परंपरायाश्च या वर्तते सपर्या सेवा, तो सपर्याजन्या शिवादि सेवाजन्या या वर्तते यत् वर्तते सुखम, तो सुख रूपः यः आलोकः वर्तते तस्य उच्छेदकः विनाशकः अयं वर्तते मोक्षः। तस्मात् कारणात् अयं महामोहः, यः महामूढ़ः भवति स शिवादि न सेवते, रुद्राक्षमालां न जपति, न च शिवालय सोपान परंपरां सेवते। तो महामोह कीदृशः अस्ति? तो युष्मत् सपर्या सुखा लोकोच्छेदिनी। युष्माकं सपर्यायाः यत् सुखं तस्य जः आलोकः अनुभवः तस्य तं सुखालोकम् उच्छेत्तुं शीलम् अस्य इति सुखालोकोच्छेदके महा मोक्ष नाम्नि महामोहे हम निधीयामहे। मोक्षे महामोहत्वारोपस्य महामोहत्वकथनस्य हेतुत्वं तत्र वर्तते युष्मत् सपर्या सुखालोकोच्छेदित्वं। मोक्षो हि शिवादि सेवाजन्य सुखानुभवं छिन्नत्ति, यतो हि मोक्षे भेदापगमः भवति, भेदः एव न भवति, सेवक भावः एव न वर्तते। तो युष्मत् स्वपर्या सुखालोकोच्छेदित्वं समस्तेन पदेन बोधितः वर्तते। तो एकं पदं समस्तं वर्तते युष्मत् स्वपर्या सुखालोकोच्छेदित्वं। तो अयं पदार्थः वर्तते एकस्य पदस्य अर्थः। अतः पदार्थः अत्र हेतुत्वेन वर्णितः वर्तते। तदेव वृत्तौ उच्यते येषु अपराधद्वये पूर्वजन्मनो अनमनं भुजपाते शस्त्रोपक्षेपः महामोहे सुखावलोकोच्छेदित्वं च यथा क्रमम् उक्त रूपो हेतुः वर्तते। तो वाक्यार्थः हेतुः अस्ति एवं अनेक पदार्थः मने पदार्थ समूहः हेतुः अस्ति, क्वचिच्च एकः एव पदार्थः हेतुः अस्ति। एवं हेतुत्वेन कारकत्वेन कारकहेतुत्वेन वर्ण्यमाणः अर्थः काव्यलिंगं वर्तते इति। काव्यलिंगं त्रिविधं भवति। एवं काव्यलिंगालंकारः भाविकालंकारश्च अद्य प्रतिपादितः।